ஹர ஹர மகாதேவா. நாட்டவர்க்கும் இறைவா போற்றி. ஜெய் சுவாமி கி ஜெய், சத்குருநாத மகாராஜ் கி ஜெய். ஓம் ध्रुवन्देनाजावरणो ध्रुवन् देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् पर्वत इवाभिचाचलिः इन्द्र इवेह ध्रुवस्तिष्ठा इह राष्ट्रमुधारज अभितिष्ठप्रतन्यतः अधरे सन्तु शत्रवः इन्द्र इव वृत्रः तिष्ठा देवीं वाचमजनयन्त देवाः तां विश्वरूपाः पशवो वदन्ति सा नो मन्त्रेषमूर्जन्वहाना धेनुर्वागस्मानुपसुष्टुदयितो सुमुहूर्तोऽस्त्वित्यनुगृह्णन्तु सुमुहूर्तोऽस्तु प्रतिष्ठितमस्तु हृद्यास्म हव्यैर्नमसोपसद्य नित्यं देवं मित्रधेयन्नोऽस्तु अनुराधानहविषावर्धयन्तः शतञ्जीवेम शरदः सवीराः श्रीगातद्बृहिणोपमन्युस्कन्देन्द्रनन्द्यादयः प्राचीना गुस्य करुणालेशाद्गदा गौरवम् मनोज्ञपुरुषं मन्दस्मितालङ्कृतं चिन्मुद्राङ्कितपुस्तपाणिनलिनं चित्ते शिवं कुर्महे क्षमालिजराधारी अग्निधारी गुरुः शिवः अंकितकरो मौनी सर्वदा वोभिरक्षतु मकारं भावनासं स्याद् विकारस्य मलत्रयं त्रिकारं जन्मशुद्ध्यर्थं पवित्रस्य तु लक्षणं यथा इन्द्रस्य वज्रं स्यात् यथा शूलमरस्य च यथा विष्णोश्च चक्रं स्यादाचार्यस्य पवित्रकम् ध्यास्मभिनमसोपसद्यामितं देवं तथेयन्नोऽस्तु नोराधानविषावर्धयन्तः शतञ्जीवेम शरदः सवीराः अमोपात्त समस्त श्रीपरमेश्वर प्रीत्यर्थं करिष्यमाणस्य कर्मणः विघ्नेन परिसमाप्य आदौ विघ्नेश्वर पूजां करिष्ये आदौ विघ्नेश्वर पूजां करिष्ये अक्षतामुत्तरतो निरस्य अपौपस्पृश्य गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आपो वा इदगुं सर्वं विश्वाभूतान्यापः प्राणा वा आपः पशव आपो नमामोऽमृतमापः सम्राणापो विराडापः स्वराडापश्छन्दाकस्यापो ज्योतिगुष्यापो जुजुगुष्यापः सत्यमापः सर्वा देवता आपो भुवः सुवराप ओम् गिजलेना गणपतिमस्त्रेणा सम्प्रोक्ष्य वजमन्त्रेणा उण्ठ्य ओं कामनन्ताय नमः धर्माय नमः काम्यानाय नमः वीराज्याय नमः ऐश्वर्याय नमः पद्माय मद्नश्योपरि गं गणपत्यासनाय नमः एकदन्तं शुभकर्णं गजवक्त्रं महोदरं पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकं ग्लां ग्लं गणपतये नमः व्यादेहाय नमः गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् ओम श्री महागणपतये नमः। अस्मिन् हरिद्राम्ये सुमुखं महागणपतिं ध्यायामि आवाहयामि आवाहन धेनुमुद्रां पाशाङ्कुश नमस्कारमुद्रां दर्शयित्वा महागणपतये नमः पादयोः पाद्यं समर्पयामि हस्तयोर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि आपोहिष्ठामयो भवस्तान ऊर्जे दधातना महिर्नाय चक्षुषे योगश्मतमोरसस्य भाजयते स्मारङ्गमामोजस्य क्षयाजनिधा आपो जनयथाचनः स्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि महागणपतये नमः। वस्त्रोत्तरीय उपवीताभरणार्थे अक्षतान् समर्पयामि दिव्यपरिमलगन्धान् धारयामि गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि इमानि अक्षतानि समर्पयामि पुष्पमालिकां समर्पयामि पुष्पैः सम्पूजयामि ॐ सुमुखाय नमः एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ गोदराय नमः ॐ विकटाय नमः ॐ गणाराजाय नमः ॐ गणाधिपाय नमः धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ रुद्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः स्कन्दपूर्वजाय नमः महागणपतये नमो नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशिने शिवसुधाय श्रीवरदमूर्तये नमो नमः। महागणपतये नमः कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि सिद्धिविनायकमूर्तिकी जय। अमोपात्त समस्त दुर्दक्षे द्वारा श्री परमेश्वर प्रीत्यर्थं शुभे दिने शोभने मुहूर्ते आद्य ब्रह्मणः
द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादीनां षष्ट्या संवत्सराणां मध्ये विश्वावसुनाम संवत्सरे दक्षिणाजने वर्षऋतौ सिंहमासे शुक्लपक्षे अद्य चतुर्थ्यां शुभतिथौ सौम्यवासरयुक्तायां चित्रानक्षत्रयुक्तायां शुभयोगशुभकर्ण एवं गुणविशेषेण विशिष्टायां अस्यां वर्तमानायां चतुर्थ्यां शुभतिथौ देवदेवस्य महादेवस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य परमेश्वरस्य सूनोः एकदन्तस्य शूर्पकर्णस्य कपित्सन्नालिकेरप्रियस्य सन्मूषिकारूढस्य चतुर्दलपङ्कजपद्मनिवासस्य पञ्चवर्णपञ्चाक्षरपरायणस्य षट्कोणपीठस्य सप्तहोत्रस्य अष्टपीठोपश्रयस्य नवनाथमहानाथस्य दशाक्षरमहमन्दायकस्य एकादशात्मकरुद्रस्य द्वादशरुद्रजगत्प्रभोः सामपञ्चदशकाय षोडशान्तकलात्मकस्य पुटिसूर्यप्रतीकासस्य सर्पयज्ञोपवीतधारणस्य समस्त वरदप्रदायकस्य अस्मिन् क्षेत्रे विराजमानस्य श्रीमते महागणपतेः परिपूर्णप्रसादफलसिद्ध्यर्थं सपरिवारसहित आदिगुरु श्री प्रज्ञादक्षिणामूर्ति अनुग्रहप्रसादसिद्ध्यर्थं श्री ओङ्कारानन्द ब्रह्मेन्द्र सरस्वत्यवधूत महास्वामिनाम् अनुग्रहप्रसादफलसिद्ध्यर्थं सिद्धिद्वारा श्रीचिद्भवानन्दाश्रमति नामाङ्किते तस्मिन् संस्थाने विद्यमानानां मुमुक्षूणां जिज्ञासूनां ब्रह्मविचारशीलानां वेदपाठशालायां सर्वेषां विद्यार्थीनां अध्यापकानाम् आश्रमकार्यालयनिर्वाहकानाम् आश्रमे विद्यमानानां कैङ्कर्यपराणां सर्वेषां शेषतः श्रीविनायकचतुर्थीमुद्दिश्य धनोपकारीणां शिवगोत्रोद्भवस्य चित्रानक्षत्रे तुलाराशो जातस्य स्कन्दरमणसूर्यनारायणशर्मणः श्रविष्ठानक्षत्रे मकरराशो जातायाः मीनाक्षी सूर्यनारायणनाम्न्याः उत्तरप्रोष्ठपदानक्षत्रे मीनराशो जातस्य श्रीकण्ठेश्वरशर्मणः अपवर्णीनक्षत्रे मेषराशो जातायाः संगीतारमणानाम्न्याः स्वातिनक्षत्रे तुलाराशो जातायाः विभारमणनाम्न्याः शिवगोत्रोद्भवस्य हस्तानक्षत्रे कन्याराशो जातायाः सुनीता नेडुङ्गडिनाम्न्याः श्रवणनक्षत्रे मकरराशो जातस्य देवप्रसादनामधेयस्य पूर्वाषाढानक्षत्रे धनुर्राशो जातस्य सुनीलकुमारनामधेयस्य शिवगोत्रोद्भवस्य शतभिषङ्नक्षत्रे कुम्भराशो जातायाः मीनाराणीनाम्न्याः अपवर्णीनक्षत्रे मेषराशो जातायाः तमिळ्सेल्वीनाम्न्याः अश्विनीनक्षत्रे मेषराशो जातायाः राजामणिनाम्न्याः ज्येष्ठानक्षत्रे वृश्चिकराशो जातस्य नवनीतकिशोरनामधेयस्य श्रविष्ठानक्षत्रे कुम्भराशो जातस्य जयकुमारनामधेयस्य शिवगोत्रोद्भवस्य उत्तरफल्गुनीनक्षत्रे कन्याराशो जातस्य सुरेशकुमारनामधेयस्य शिवगोत्रोद्भवस्य चित्रानक्षत्रे कन्याराशो जातस्य राजेशकुमारनामधेयस्य जन्मनक्षत्रे जन्मराशो जातस्य कार्तिक विनायकनामधेयस्य कश्यपगोत्रोद्भवस्य रोहिणीनक्षत्रे वृषभराशो जातस्य महादेवशर्मणः रोहिणीनक्षत्रे वृषभराशो जातायाः धरित्री लक्ष्मी धृतिलक्ष्मीनाम्न्याः पुष्यनक्षत्रे कर्कटकराशो जातायाः लक्ष्मी महादेवन्नाम्न्याः श्रविष्ठानक्षत्रे मकरराशो जातस्य सूर्यनारायणशर्मणः शिवगोत्रोद्भवस्य मघानक्षत्रे सिंहराशो जातस्य मुत्तुविजयन्नामधेयस्य श्रविष्ठानक्षत्रे मकरराशो जातायाः कलैचल्वीनाम्न्याः पूर्वाषाढानक्षत्रे धनुर्राशो जातायाः भुवनशम्बिकैनाम्न्याः आर्द्रानक्षत्रे मिथुनराशो जातस्य गौतमनामधेयस्य पूर्वाषाढनक्षत्रे कुम्भराशो जातस्य दशिन्शेखजीबीनामधेयस्य शिवगोत्रोद्भवस्य अनुराधानक्षत्रे वृश्चिकराशो जातस्य सेन्दिल्कुमारनामधेयस्य श्रविष्ठानक्षत्रे कुम्भराशो जातायाः श्रीनिधिनाम्न्याः पूर्वाषाढनक्षत्रे धनुर्राशो जातस्य श्रीहरिनामधेयस्य आश्लेषानक्षत्रे कर्कटकराशो जातायाः सुगन्धिनाम्न्याः शिवगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराशो जातायाः मनोन्मनीनाम्न्याः शिवगोत्रोद्भवस्य हस्तानक्षत्रे कन्याराशो जातस्य पुरुषोत्तमनामधेयस्य अनुराधानक्षत्रे वृश्चिकराशो जातायाः अनुराधानाम्न्याः रोहिणीनक्षत्रे वृषभराशो जातस्य विष्णुप्रियन्नामधेयस्य कृत्तिकानक्षत्रे वृषभराशो जातस्य अम्बरीशप्रियन्नामधेयस्य भरद्वाजगोत्रोद्भवस्य चित्रानक्षत्रे तुलाराशो जातस्य चन्द्रशेखरशर्मणः शिवगोत्रोद्भवस्य श्रवणनक्षत्रे मकरराशो जातस्य सम्पत्कनकराजुनामधेयस्य अपभरणीनक्षत्रे मेषराशो जातायाः अदितीनाम्न्याः रोहिणीनक्षत्रे वृषभराशो जातस्य
राघवनामधेयस्य उत्तरफल्गुनिनक्षत्रे सिंहराशौ जातायाः सङ्गीतानाम्न्याः शिवगोत्रोद्भवस्य जन्मनक्षत्रे धनुर्राशौ जातस्य रङ्गराजनामधेयस्य जन्मनक्षत्रे कन्याराशौ जातायाः रञ्जितं नाम्न्याः पूर्वप्रोष्ठपदानक्षत्रे कुम्भराशौ जातस्य राजा रमेशनामधेयस्य जन्मनक्षत्रे जन्मराशौ जातायाः रतियळगुनाम्न्याः पूर्वाषाढनक्षत्रे धनुर्राशौ जातायाः प्रतीक्षानाम्न्याः जन्मनक्षत्रे मेषराशौ जातस्य मनोहरनामधेयस्य वादलगोत्रोद्भवस्य मूलाक्षधनुराशौ जातस्य वेङ्कटरामशर्मणः भारद्वाजगोत्रोद्भवायाः अनुराधानक्षत्रे वृश्चिकराशौ जातायाः रञ्जनीनाम्याः मुद्गलगोत्रोद्भवस्य आर्द्रानक्षत्रे मिथुनराशौ जातस्य अमलकिरणनामधेयस्य स्वातिनक्षत्रतुलाराशौ जातायाः राजेश्वरीनाम्याः एतेषां सर्वेषां सह कुटुम्बानां क्षेमस्थैर्यधैर्यवीर्यविजयाभयायुरारोग्यैश्वर्याणाम् अभिवृद्ध्यर्थं धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्ध्यर्थं सिद्धिमहागणपति अनुग्रहप्रसादेन चिन्तितमनोरथ अवाप्यर्थं समस्त कार्यनिर्विघ्नता साङ्गफल सिद्ध्यर्थं समस्त शत्रुबाधा दृष्टिबाधानां निवृत्त्यर्थं सर्वेषां सकलविधयोगक्षेमादिशेषोऽभिवृद्ध्यर्थम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् महागणपतये नमो नमः यथास्थानं प्रतिष्ठापयामि वनात्ते क्षेमाय पुनरागमनाय च ॐ भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवापुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् त्वं देहत्रजातीतः त्वं कालत्रजातीतः त्वं मूलाधारस्थितोऽसि नित्यम् विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतद्धर्मशीर्षङ्योधीते सब्रह्मभूजाय कल्पते स वै श्रवणोपमो भवति यो राजेर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यस्याद्यसमिद्भिर्यजति स सर्वं लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वाजत्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते त्वमेव केवलं कर्तासि त्वमेव केवलं भर्तासि त्वमेव केवलं भर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपं बिन्दुरुत्तररूपं नादस्सन्धानं गणादीं पूर्वमुच्चार्य वर्णादीं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुरसितं तारेण रुद्धम् एतुलम्बोदराजैकदन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि अनुस्वारः परतरः अर्धेन्दुलसितं तारेण रुद्धम् एतत्तव मनुस्वरूपं सर्वं जगदिदं तैलजमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभः ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं सत्यत्र्यात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्मभूर्भुवस्सुवरो नादीं गुरुचार्यवनादीं निरन्तरम् अनुस्वारः परतरः अर्धेन्द्रलसितं तारेण रुद्धम् एतत्तवमनुस्वरूपं कारपूर्वरूपं कारामध्यमरूपम् अनुस्वारशान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं ब्रह्मिदासन्धिः एषा गणेशविद्या कनकऋषिः गायत्री छन्दः श्रीमहागणपतिदेवता ॐ गङ्गणपतये नमः देवदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्
एकदन्तं चतुरस्रं वासुमं कुशधारिणम् अभयं वरदं वस्तेभ्यानां मुषगधितं रक्तं लम्बोदरं सुरभकर्णकमृत्यवससं रक्तगन्धानि रिक्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुगम्बिनं देवं जगत्कारणमुजुरम् आविर्भूतं सृष्टाकुले स्पृशातरम् एवं ध्यायित्या नित्यं जयोगी योगिनामरः मावराधपदे नमः गणपतये नमः प्रभवे नमस्ते सर्वोदराय गणन्दाय सुमनासुरे सुसुराय श्रीमतमुतये नमो नमः देवस्य त्वासविदुः प्रथमे इष्टं च वीतं च उभे च नोद्या वा पृथिवी अगुंहसस्पाताम् इह गतिर्वामस्येदं च नमो देवेभ्यः द्रुपदादिवेन्मुमुचानः स्विन्नस्नात्वीमलादिव भूतं पवित्रेणेवाज्यम् अपश्युं हन्तु मैनसः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि सिद्धिविनायकमूर्तये नमः नीराजनं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि सिद्धिविनायकमूर्तिके जाते कुन्दमुखानि च 21 संख्यानि ग्रहाणगणनायक सिद्धिविनायकाय नमः पुष्पाणि पूजयामि पुष्पैः पूजयामि अथ अंगपूजा ओं विनायकाय नमः वक्षः पूजयामि ओं पाशच्छिदे नमः पार्श्वे पूजयामि ओं हेरम्बाय नमः हृदयं पूजयामि ओं मदोत्कटाय नमः कंठं पूजयामि ओं स्कन्दाग्रजाय नमः स्कन्धो पूजयामि ओं हरसुताय नमः हस्तान् पूजयामि ओं ब्रह्मचारिणे नमः बाहून् पूजयामि ओं सुमुखाय नमः मुखं पूजयामि ओं एकदन्ताय नमः दन्तं पूजयामि ओं विघ्ननेत्रे नमः नेत्रे पूजयामि ओं शूर्पकर्णाय नमः कर्णो पूजयामि ओं फालचन्द्राय नमः फालं पूजयामि ओं नागाभरणाय नमः नासिकां पूजयामि ओं चिरातनाय नमः चुबुकं पूजयामि ओं स्थूलोष्ठाय नमः ओष्ठौ पूजयामि ओं गणन्मदाय नमः कचान् पूजयामि ओं शिवप्रियाय नमः शिरः पूजयामि ओं सर्वमङ्गलसुताय नमः सर्वाण्यङ्गानि पूजयामि अथ 21 पत्रपूजा ओं उमासुताय नमः माचीपत्रं समर्पयामि ओं हेरम्बाय नमः बृहतीपत्रं समर्पयामि ओं लम्बोदराय नमः बिल्वपत्रं समर्पयामि ओं द्विरदाननाय नमः दूर्वापत्रं समर्पयामि ओं धूमकेतवे नमः धुत्तरपुष्पं पत्रं समर्पयामि ओं बृहते नमः बदरीपत्रं समर्पयामि ओं अपवर्गदाय नमः अपामार्गपत्रं समर्पयामि श्रीवरसिद्धिविनायकाय नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि ओं सप्रथसभां मे गोपाय तानिन्द्रियावतः कुरु अहे बुद्धिजमन्त्रं मे गोपाय ऋचस्सामानियजोगुंषि सिद्धिविनायकमूर्तये नमः अलङ्कारदीपं दर्शयामि ओं नक्षत्रेभ्यो नमः अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रिया यमासां विचक्षणम् अविरासन्तिहोतना यस्य भान्तिरश्मजो यस्य केतवः देवा विश्वा भुवनानि सर्वा कृत्तिकाभिरभिसंवसानः देवस्तु विदे दधातु सिद्धिविनायकाय नमः नक्षत्रदीपं दर्शयामि ओं नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् सिद्धिविनायकाय नमः सप्तमुख आज्यनीराजनदीपं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि सिद्धिविनायकमूर्तिकी कर्मरान प्रजजातनेन त्यागेनेके अमृतत्वमाशुः प्रेरणागनीरन्वाया विभाजते तद्विदयो विशन्ति वेदान्तर्विज्ञानसुनिश्चितार्थाः संन्यासयोगाग्रते शुद्धसत्त्वाः ते ब्रह्मलोके तुपरान्तकाले परामृतात्मनिमुच्यन्ति सर्वे वक्रं विपापं परमेश्वरभूतैकं पुण्डरीकं पुरमध्यशक्यस्थम् तत्रापि लक्ष्मणगणं विशोकस्तस्मिन् गणन्तस्तुपासितव्यं यो वेदादोस्तरः प्रोक्तो वेदान्ते च प्रतिष्ठितः
गुरुर्विष्णु गुरुदेवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः गुरवे सर्वलोकानां भिषजे भवरोगिणां विषये सर्वविद्यानां दक्षिणामूर्तये नमः गुरुचरणाभ्यां नमो नमः। कमलमध्ये दीपवद्वेदसारं प्रणवमतर्कं योगिषध्यानगम्यं हरिशिवयोगं सर्वभूतस्थमेकं सकलबिम्बमनसा वै ध्यायते शैवयोगी।